सर्वेषां मम विनीत नमस्कारः। अस्माकं पाठस्य नाम मामक देशः। भारतदेशो मामक देशः, सुन्दरदेशोऽयम्। भारतदेशो मामक देशः, सुन्दरदेशोऽयम्। पुण्यपुरातन संस्कृतिधारा प्रवहत्यनवरतम् प्रवहत्यनवरतम्। भारतदेशो मामक देशः, सुन्दरदेशोऽयम्। पुण्यपुरातन संस्कृतिधारा प्रवहत्यनवरतम् प्रवहत्यनवरतम्। स्नेहत्यागः शौर्यधर्मो दानं भूतदया। स्नेहत्यागः शौर्यधर्मो दानं भूतदया। भारतदेशे जीवनविजये एते एते ह्याधारा। भिन्नो वेषो भिन्ना भाषा भिन्नं रूपमपि। भिन्नो वेषो भिन्ना भाषा भिन्नं रूपमपि। तथापि सर्वो भारतदेशे निवसन्त्येकमना। तथापि सर्वे भारतदेशे निवसन्त्येकमना निवसन्त्येकमना। भारतदेशो मामक देशः, सुन्दरदेशोऽयम् सुन्दरदेशोऽयम् सुन्दरदेशोऽयम्। भारतदेशो मामक देशः, सुन्दरदेशोऽयम्। भारतदेशो मामक देशः, सुन्दरदेशोऽयम्। पुण्यपुरातन संस्कृतिधारा प्रवहत्यनवरतम् प्रवहत्यनवरतम्। भारतदेशो मामक देशः, सुन्दरदेशोऽयम्। पुण्यपुरातन संस्कृतिधारा प्रवहत्यनवरतम् प्रवहत्यनवरतम्।